श्रीगुरुभ्यो नमः। प्राक्कक्षायां यद्यपि इति ग्रन्थः अस्माभिः दृष्टः आसीत्। यद्यपि धर्माधर्मवदृष्टविशेषात्मको इति ग्रन्थः व्याख्यापुरस्सरं दृष्टः आसीत्। इदानीं तत्रैव विशेषतः व्याख्यानम् उच्यते। अयमर्थः धर्मः अपूर्वमेव न यागादिक्रियारूपः, अन्यथा कर्मनाशाजलस्पर्शकीर्तनादिना धर्मस्य नाश्यत्वं न स्यात्। न हि तेन यागादेर्नाशः प्रतिबन्धो वा कर्तुं शक्यते, जलस्पर्शादितः पूर्वमेव यागादेरुत्पन्नत्वात्। योग्यविभुविशेषगुणानां स्वोत्तरोत्पन्नगुणनाश्यत्वात् इच्छात्मकयागस्य तृतीयक्षणे एव नष्टत्वात्। तत्र धर्मशब्देन अपूर्वमेव विवक्षितम् इत्येवं निरूप्यते। अत्र यद्यपि इति ग्रन्थः एव चलति इति तस्य व्याख्यानम् अयं न वस्तुतः मीमांसकानाम् अभिप्रायः इति मन्तव्यं। यद्यपि इति ग्रन्थव्याख्यानं चलति। अतः धर्मशब्देन अपूर्वमेव ग्राह्यं न यागादिक्रियारूपः। यागादिक्रियारूपः अर्थः अत्र ग्रहीतुं न शक्यते। यदि यागादिक्रियारूपः अर्थः गृह्यते, अन्यथा कर्मनाशाजलस्पर्शकीर्तनादिना धर्मस्य नाश्यत्वं न स्यात्। कर्मनाशनदीजलस्पर्शेन धर्मस्य नाशः भवति इत्युक्तं। तत् इदानीं वक्तुं न शक्यते। यागरूपधर्मस्य नाशः कर्मनाशजलस्पर्शेन भवति इति वक्तुं न शक्यते। कीर्तनादिना धर्मस्य नाशत्वं न स्यात्। मया एतावत् यथा एवमेव मनुष्ठितम् इत्येवं यत् कीर्तनादिकं यदस्ति, तेनापि धर्मस्य नाशो भवति इति पूर्वमुक्तं। तद् अपि इदानीं न स्यात्। तादृशयागस्य नाशः उपपादयितुं न शक्यते। किमर्थं? न हि तेन यागादेर्नाशः प्रतिबन्धो वा कर्तुं शक्यते। तेन कर्मनाशजलस्पर्शेण कीर्तनेन वा यागादेर्नाशो वा प्रतिबन्धो वा कर्तुं न शक्यते। किमर्थं? जलस्पर्शादितः पूर्वमेव यागादेरुत्पन्नत्वात्। यागः पूर्वमेव उत्पन्नः अस्ति। तर्हि तत्र यागस्य उत्पत्ति अनन्तरं कर्मनाशाजलस्पर्शः कालान्तरे क्रियते। अतः अत्र पूर्वमेव यागस्य उत्पत्तिरस्ति इति कृत्वा तेन तस्य यागस्य नाशः प्रतिबन्धः इत्यादि वक्तुं न शक्यते। वस्तुतः अत्र किं वक्तव्यं? जलस्पर्शादितः पूर्वमेव यागादेः नष्टत्वादिति वक्तव्यम्। अत्र तु उत्पन्नत्वादिति लिखितं। कः आशयः इति चेत्, यस्य जलस्पर्शादि पदार्थस्य कीर्तनस्य वा यागादेर्नाशकत्वम् अङ्गीकार्यं, प्रतिबन्धकत्वं वा अङ्गीकार्यं, ततः पूर्वमेव अयम् उत्पन्नः ततः पूर्वमेव अयम् उत्पन्नश्चेत् तस्य प्रतिबन्धः वक्तुं न शक्यते इत्यभिप्रायेण अत्र उत्पन्नत्वादिति शब्दः उक्तः। प्रतिबन्धं मनसि निधाय उत्पन्नत्वात् इत्येवम् अत्र शब्दः उक्तः। तर्हि अत्र नाशः तर्हि तेन भवितुमर्हति। यागः उत्पन्नः, जलस्पर्शेण यागस्य नाशो भवति इति चेत् योग्यविभुविशेषगुणानां स्व उत्तर उत्पन्नगुणनाश्यत्वात् इच्छात्मकयागस्य तृतीयक्षणे एव नष्टत्वात्। यागः इच्छारूपः इति मीमांसकानां सिद्धान्तः। इच्छा योग्यविभुविशेषगुणः अस्ति। योग्यः प्रत्यक्षयोग्यः पदार्थः अस्ति यागः। विभुविशेषगुणः अस्ति। आत्मनि विद्यमानः विशेषगुणः अस्ति यागः, इच्छारूपयागः। तर्हि तेषां योग्यविभुविशेषगुणानाम् एकः नाशकः प्रसिद्धः कः इति चेत् स्वोत्तरोत्पन्नगुणः। स्वस्य उत्तरकाले उत्तरक्षणे स्वस्य आत्मनि उत्पत्स्यमानः यः गुणः, तेनैव पूर्वोत्पन्नस्य गुणस्य नाशो भवति इत्येवम् अस्ति कश्चित् कार्यकारणभावः। योग्यविभुविशेषगुणानां स्व उत्तरोत्पन्नगुणनाश्यत्वम् इत्येवम्। तर्हि यागः इच्छारूपः, योग्यश्च विभुविशेषगुणश्च। तर्हि तस्य स्व उत्तर उत्पन्नः यः गुणः, तेनैव नाशः भवति तृतीयक्षणे। प्रथमक्षणे यागः उत्पद्यते, द्वितीयक्षणे आत्मनि अन्यत् किञ्चित् ज्ञानादिकम् उत्पद्यते। तेन ज्ञानादिना
इच्छारूपस्य यागस्य नाशः तृतीयक्षणे भवति। तर्हि तृतीयक्षणे एव नष्टत्वात् तर्हि यागः इच्छारूपयागः तृतीयक्षणे एव स्वयं नष्टः अस्ति। स्वयमित्यत्र स्वोत्तरोत्पन्नगुणवशात् नष्टः अस्ति। तर्हि यदा कालान्तरे देशान्तरं गत्वा तत्र कर्मनाशात् जलस्य स्पर्शः क्रियते अथवा कालान्तरे स्वस्य कर्मणः सङ्कीर्तनं यदा क्रियते तत्काले तु यागः नष्टः एव अस्ति इति। अतः तेन यागादिर्नाशो वा प्रतिबन्धो वा वक्तुं न शक्यते, कर्तुं न शक्यते इत्येवम् अंशः उक्तः। अतः अत्र धर्मशब्देन यागः धर्तुं न शक्यते इत्यंशः। तस्य आशुविनाशित्वेन नाशकारण अनपेक्षत्वाच्च किञ्च इदमपि अन्यदपि उच्यते दूषणं। यागादिः आशुविनाशिपदार्थः अस्ति। आशु शीघ्रमेव नश्यति, नाम तृतीयक्षणे एव नश्यति। अतः तस्य कृते नाशकारणं किञ्चित् वक्तव्यम् इति निर्बन्धः नास्ति। नाशं प्रति कारणं कदा विशेषतः निरूपणीयं भवति इति चेत् स्थायीपदार्थः अस्ति कश्चित्, तर्हि तस्य नाशः अनेन भवति इत्येवं विशेषतः वक्तव्यमापद्यते। यथा रूपं स्थायीपदार्थः अस्ति, यावत्पर्यन्तं घटः न नश्यति तावत्पर्यन्तं रूपं स्थातुं प्रभवति इति स्थितिः। तर्हि तत्र विशेषतः निरूपयितुं शक्यते पाकेन रूपं नश्यति, पाकवशात् रूपस्य नाशः भवति इत्येवं विशेषतः कार्यकारणभावः। स्थायीपदार्थस्य स्थले विशेषतः नाशकस्य अपेक्षा भवितुमर्हति। आश्रयनाशेन नाशो वा विरोधिगुणान्तरेण नाशो वा इत्येवं किञ्चित् वक्तव्यम् आपतति। परन्तु अयं शीघ्रमेव स्वयं तृतीयक्षणे एव नश्यति, तर्हि तस्य पुनः नाशकारणान्तर अपेक्षेव नास्ति, तस्य निरूपणमपि कर्तुं न शक्यते इत्येवम् अभिप्रायेण अयं ग्रन्थः अस्ति। तस्य आशुविनाशित्वेन नाशकारण अनपेक्षत्वाच्च अधर्मोऽपि अपूर्वमेव। नैयायिकानां मते अधर्म इति शब्देनापि अपूर्वमेव लक्ष्यते। निषिद्धकर्मजन्यः भवति अधर्मः। अन्यथा प्रायश्चित्तादिना तस्य नाश्यत्वं न स्यात्। इदं पूर्वम् अत्र उक्तमस्ति। प्रायश्चित्तेन नश्यन्ति पापानि सुमहान्त्यपि इति एकं वाक्यं पूर्वम् अत्र निरूपितं। प्रायश्चित्तेन नश्यन्ति पापानि सुमहान्त्यपि इति वाक्यं पूर्वमुक्तं। तादृशवाक्यानुरोधेन कः अर्थः लभ्यते इति चेत् प्रायश्चित्तानुष्ठानं क्रियते चेत् पापस्य नाशो भवति इत्यर्थः लभ्यते। सः अर्थः अत्र पुनः उच्यमानः अस्ति। प्रायश्चित्तादिना तस्य नाशत्वं न स्यात्। इदानीं कलञ्जभक्षणं कृतं चेत् अधर्मः आत्मनि उत्पद्यते। तादृश अधर्मपदार्थस्य अधर्मरूपस्य अपूर्वस्य प्रायश्चित्तेन नाशः भवति इत्यनेन वाक्येन अस्माभिरवधारितम्। प्रकृते इदानीम् अधर्मशब्देन कलञ्जभक्षणं निषिद्धं कर्म एव अधर्मशब्देन स्वीक्रियेत, तर्हि तस्य कर्मणः प्रायश्चित्तेन नाशः इति कथं वक्तुं शक्यते इत्येवं। न हि तेन ब्रह्महत्यादीनां नाशः प्रतिबन्धो वा विधातुं शक्यते। तेन इत्यनेन प्रायश्चित्तेन इत्यर्थः। प्रायश्चित्तेन ब्रह्महत्यारूपनिषिद्धस्य कर्मणः मीमांसकानाम् अधर्मशब्दबोध्यत्वेन अभिप्रेतं यत् कर्म ब्रह्महत्यादिकं, तस्य कर्मणः नाशः प्रायश्चित्तेन कर्तुं शक्यते वा? न शक्यते। यतोहि ब्रह्महत्या इति काचन क्रिया, सा च पूर्वमेव संवृत्ता अस्ति, नष्टा च अस्ति इत्येवम्। प्रतिबन्धो वा वक्तुं न शक्यते, यतोहि ब्रह्महत्या सञ्जाता अस्ति, उत्पन्ना अस्ति इत्येवम्। अतः भवत्सम्मतधर्माधर्म असिद्धिः। भवत्सम्मतः नाम मीमांसकसम्मतः यः धर्मः यश्च वा अधर्मः सः साधयितुं न शक्यते इत्येवं। न च अपूर्वात्मकधर्माधर्मावेव गृह्येताम्। तर्हि तत्र अथातो धर्मजिज्ञासा इत्यस्मिन् स्थले अपूर्वात्मकधर्माधर्मयोरेव ग्रहणं भवतु, क्रियात्मकधर्मस्य ग्रहणम् इत्येवम् आग्रहः किमर्थम्? एवमेव स्वीक्रियताम्, गृह्येताम्। अत एव जैमिनिना चोदनापुनरारम्भः इत्यधिकरणे तत् साधितम्।
चोदना पुनरारम्भः इत्यस्मिन् अधिकरणे अपूर्वं जैमिनिना साधितमस्ति। इदम् अपूर्वाधिकरणमित्येव उच्यते। चोदना पुनरारम्भः इति सूत्रम् अपूर्वाधिकरणस्य सूत्रम्। अस्मिन् सूत्रे अनेन सूत्रेण जैमिनिना अपूर्वं साधितम्। अतः अपूर्वमेव धर्मशब्दवाच्यं भवतु धर्मजिज्ञासा इत्यत्र अपूर्वजिज्ञासा इत्येव भवतु, यतोहि जैमिनिना सह अंशः साधितः एव अस्ति किल इति। कथम् इत्याद्यंशः तत्र सूत्रानुरोधेन उच्यते। आरम्भः पुनरारम्भः इत्यस्ति। आरभ्यते इत्यारम्भः अपूर्वम्। तत्र कर्मणा इदम् आरभ्यते उत्पद्यते इत्यभिप्रायः। आरभ्यते उत्पद्यते इत्यारम्भः अपूर्वम्, उत्पत्स्यमानमित्यर्थः। तत् पुनर्यागेन उत्पाद्यते। यागादिना पुनरारम्भः इत्यस्ति। तत् पुनः यागेन उत्पाद्यते, यागेन तस्य उत्पत्तिः स्वीक्रियते। यतः यागस्वर्गसाध्यसाधनभावः वाक्येन चोदना, चोदना नाम विहिता इत्यर्थः। साध्यसाधन यागस्वर्गयोर्मध्ये यः साध्यसाधनभावः अस्ति सः वाक्येन विहिता अस्ति। चोदना पुनरारम्भ इत्यत्र चोदनाशब्दस्य विहिता इत्यर्थः अत्र स्वीकृतः अस्ति। वाक्येन यस्मात् चोदना अस्ति, विधानमस्ति साध्यसाधनभावस्य, तस्मात् अपूर्वं पुनः यागेन जायते इत्यस्माभिः स्वीक्रियते इत्येवं चोदना पुनरारम्भः विहितत्वादेव पुनः यागेन अपूर्वमपि जायते इत्येवमर्थः सूत्रस्य। अस्मिन् सूत्रे अपूर्वं साधितमेव अस्ति। तर्हि धर्मजिज्ञासा इत्यत्र धर्मशब्देन अपूर्वमेव गृह्यताम् इत्येवं शङ्कायाः आशयः। तत्सूत्रार्थः अतः अपूर्वमेव गृह्यतामिति न च वाच्यं। किमर्थम्? प्रत्यध्याये अपूर्वस्य विचाराभावेन तद्विचारस्य शास्त्रप्रतिज्ञाविषयत्व अयोगात् इति बोध्यम्। प्रत्येकम् अध्याये अपूर्वस्य विचारो नास्ति। तत्र यथा प्रतिज्ञा अस्ति, प्रतिज्ञासूत्रं यथा अस्ति तथा अग्रिमेष्वधिकरणेषु विचारः कर्तव्यः। प्रतिज्ञासूत्रे धर्मजिज्ञासा इत्यत्र धर्मशब्देन यदि अपूर्वं स्वीकृतं स्यात् तर्हि प्रति अध्याये प्रत्येकम् अध्याये अपि अपूर्वस्यैव विचारः कर्तव्यः स्यात्। प्रत्येकमधिकरणेऽप्यपूर्वस्य विचारः कर्तव्यः स्यात्, परन्तु तथा नास्ति। प्रत्यध्याये अपूर्वस्य विचारो नास्ति, अतः तद्विचारस्य शास्त्रप्रतिज्ञाविषयत्वयोगात्। तस्मात् किम् उन्नेतुं शक्यते? शास्त्रप्रतिज्ञाविषयत्वेन अपूर्वं विवक्षितम् इति वक्तुं न शक्यते, यतोहि प्रत्येकम् अध्याये अपूर्वस्य विचारः अस्ति इति वक्तुं न शक्यते। धर्मस्य क्रियारूपधर्मस्य क्रियायाश्च विचारः वर्तते एव। अतः यदि अपूर्वं धर्मपदेन प्रतिज्ञासूत्रे विवक्षितं स्यात् तर्हि प्रत्येकम् अध्याये तस्य शास्त्र विचारः प्रत्येकमध्याये तस्यैव विचारः कृतः स्यात्, तथा तु न दृश्यते इति। अतः स्वोक्तार्थ उपष्टम्भकतया भागवतवचनं दर्शयति। तस्मात् अपूर्व धर्मपदेन प्रतिज्ञासूत्रे धर्मपदेन अपूर्वमेव विवक्षितमिति वक्तुं न शक्यते। क्रियायाः ग्रहणं कर्तव्यम् अवश्यं, परन्तु तत् कथं साधयितुं शक्यते? अन्यत्र धर्मः क्षरते इत्यादिषु स्थलेषु अपूर्वमेव स्वीकर्तव्यं भवति अनायत्य। यागः स्वीकर्तुं न शक्यते इति प्रतिबन्धः वा नाशो वा तेन वक्तुं न शक्यते इत्यादि निरूपितं किल इति चेत् स्वोक्तार्थोऽपि तत्र प्रमाणमूलकः एव अस्ति। स्वोक्तार्थः इत्यस्य धर्मशब्देन क्रिया अपि विवक्षिता इत्ययः अंशः तत्प्रतिपादकं भागवतवचनं प्रदर्शयति। स्वोक्तार्थ उपष्टम्भकतया स्वस्य यः स्वेन उक्तः यः अर्थः क्रियारूपधर्मशब्देन क्रियापि बोद्धुं शक्यते इति यः अर्थः तदुपष्टम्भकतया तत्प्रतिपादकतया भागवतवचनं प्रदर्शयति धर्मस्वनुष्ठितः पुंसाम्। अत्र मूले धर्मः स्वनुष्ठितः इत्यस्ति, अत्र धर्मस्त्वनुष्ठितः इत्यपि पाठभेदः अस्ति। वस्तुतः भागवते धर्मः स्वनुष्ठितः पुंसामित्येव अस्ति। अस्य अवशिष्टो भागः विश्वक्सेन कथासु यः नोत्पादयेद् यदिरतिं श्रम एव हि केवलम् इत्येवं भागवतमहापुराणे प्रथमे स्कन्धे द्वितीयाध्याये 8मः अयं श्लोकः।
धर्मः स्वनुष्ठितः पुंसां समीचीनतया अनुष्ठितः धर्मः विश्वक्सेन कथासु यः विश्वक्सेनः विष्णुः तस्य कथासु विष्णुकथासु यदि न उत्पादयेद् रतिं विष्णुकथासु यदि रतिम् इच्छां यदि नोत्पादयेत् तादृशकथाश्रवणे इच्छां यदि नोत्पादयेत् प्रीतिं यदि नोत्पादयेत् तर्हि स्वनुष्ठितः धर्मोऽपि श्रम एव हि केवलं समीचीनतया अनुष्ठितः धर्मः केवलं श्रमाय एव भवति एवम् अत्र श्लोकस्य अर्थः। अत्र तावत् ग्राह्यः अंशः कः इति चेत् धर्मः स्वनुष्ठितः इत्यस्ति अनुष्ठितः अनुष्ठितः इति शब्दः एव अत्र मुख्यभूतः अस्ति। अनुष्ठितः नाम अनुष्ठानविषयीभूतः। प्रकृते अनुष्ठानं क्रियायाः भवति पूर्वस्य सिद्धपदार्थस्य अनुष्ठानमित्यादि न भवति। अतः अनुष्ठितः अनुष्ठानविषयीभूतः धर्मः इत्यनेन तस्य धर्मशब्देन क्रियायाः एव ग्रहणम् इत्यर्थः अस्माभिरुन्नेतुं शक्यते। अतः धर्मः स्वनुष्ठितः इति इत्यत्र धर्मशब्देन क्रियायाः एव ग्रहणं बादरायणैः व्यासैः विवक्षितम् इत्येवम् अत्र वक्तुं शक्यते। तत्र पुनः मूले धर्मस्वनुष्ठितः पुंसाम् इत्यादौ इति आदिशब्दप्रयोगः कृतः। आदिशब्देन किं ग्राह्यम् इति निरूप्यते। आदिपदेन धर्मञ्चरति इति पाणिनिस्मृतेः इज्याचारदयाहिंसा दानस्वाध्यायकर्मणाम् अयन्तु परमो धर्मो यद्योगेनात्मदर्शनम् इति स्मृतेः धर्मञ्चर इत्यादि श्रुतेश्च ग्रहणम्। इत्यादौ इति मूले आदिशब्देन धर्मञ्चरति इति पाणिनिसूत्रस्य ग्रहणं कर्तुं शक्यते। तत्र धर्मञ्चरति चरति इति शब्दः अस्ति। आचरति इत्यर्थः आचरणं करोति इत्यर्थः। तर्हि तत्र धर्मम् आचरति तर्हि आचरणं तावत् क्रियायाः एव भवति इति कृत्वा पाणिनीयसूत्रेपि धर्मशब्देन क्रियायाः एव विवक्षा अस्ति इति वक्तुं शक्यते इत्येकम्। इज्याचारदयाहिंसा दानस्वाध्यायकर्मणाम् इज्या यागः आचारः दया प्राणिषु अहिंसा दानं स्वाध्यायः इत्येवं कर्मणां मध्ये अयन्तु परमो धर्मः यद्योगेनात्मदर्शनम् योगेन आत्मदर्शनमेव परमः धर्मः श्रेष्ठः धर्मः इत्येवं कथनमस्ति। अत्र ग्राह्यांशः कः इति चेत् इज्या यागः आचारः इत्येवं क्रियायाः अत्र ग्रहणमस्ति इति कर्मणां तेषां मध्ये अयं परमः धर्मः यागादिषु मध्ये आत्मदर्शनमिति परमः धर्मः इत्यदि उच्यते यागस्यापि धर्मत्वमस्ति इति लभ्यते। अन्यथा यागादिषु मध्ये आत्मः श्रेष्ठः धर्मः इति नोपपद्यते। अतः इज्याशब्दवाच्यस्य यागस्यापि धर्मत्वम् अत्र उक्तं भवति इति। अतः अस्याः स्मृतेरपि ग्रहणम् आदिशब्देन कर्तुं शक्यते। अनन्तरं धर्मञ्चर इत्यस्ति। तत्र धर्मञ्चर इति वेदे तैत्तिरीयोपनिषदि वर्तते। तत्र चर आचर आचरणं करोतु इत्यर्थः धर्माचरणं करोतु इति। तत्र आचरणं कस्य भवति इति पुनः क्रियायाः एव भवति इति अत्रापि धर्मशब्देन क्रियायाः ग्रहणं कृतमस्ति वेदेपि तथा ग्रहणं क्रियायाः ग्रहणं कृतमस्ति इति लभ्यते उन्नेतुं शक्यते। अतः इत्यादि श्रुतेश्च ग्रहणं तत्र निरूपणं क्रियते। इज्याचार इत्यादि स्मृतिवचने कथं यागस्य धर्मत्वं साधयितुं शक्यते इति निरूप्यते। इज्याचार इत्यादि स्मृतिवचने येषां मध्ये अयं परमो ब्राह्मणः इत्यत्र षष्ठ्यन्तपदनिर्दिष्टानां ब्राह्मणत्ववत् इज्यादीनां धर्मत्वं स्पष्टं प्रतीयते। तत्र येषां मध्ये अयं परमो ब्राह्मणः इति किञ्चित् वाक्यं स्वीकुर्मः। केचन तत्र 10 जनाः वर्तन्ते। येषां मध्ये एतेषु 10 जनेषु मध्ये
अयं ब्राह्मणः परमः ब्राह्मणः अस्ति इत्येवमिति निरूप्यते, तर्हि अवशिष्टानां नवानां ब्राह्मणत्वमस्तीति गम्यते। एतेषु मध्ये अयं परमः ब्राह्मणः चेत् अवशिष्टाः ब्राह्मणाः वर्तन्ते, अयं तु परमब्राह्मणः अस्ति इत्येवमर्थः। तदेव अत्र षष्ठ्यन्तपदनिर्दिष्टानां ब्राह्मणत्वम् अस्तीति यथा गन्तुं शक्यते, षष्ठ्यन्तनिर्दिष्टो नाम येषां मध्ये इति षष्ठ्यन्ततया एतच्छब्देन बोध्य पुरुषाः ये वर्तन्ते तेषां ब्राह्मणत्वमस्ति इति यथा वक्तुं शक्यते, तद्वत् इज्यादीनां धर्मत्वं स्पष्टं प्रतीयते। इज्याचारदयाहिंसा दानस्वाध्यायकर्मणां मध्ये अयं तु परमो धर्मः इत्यत्र अत्रापि षष्ठ्या यागस्य निर्देशः अस्ति, तस्यापि धर्मत्वमस्ति इत्युन्नेतुं शक्यते। धर्मञ्चर धर्मस्त्वनुष्ठितः इत्यादि श्रुतिस्मृतिभ्यः क्रियादिकस्य धर्मत्वमिति स्पष्टमेव अवगम्यते। आचरणं करोतु अनुष्ठितः इत्येवं रीत्या तत्र आचरणमिति शब्दो वा अनुष्ठानशब्दो वा क्रियायां भविष्यति, अन्यत्र न भवति इति कृत्वा तत्र क्रियापरत्वं स्पष्टतया अवगन्तुं शक्यते। तदाह तज्जनकेति, तत्र तज्जनकविहितक्रिया विहितनिषिद्धक्रियायामपि धर्माधर्मशब्दप्रयोगात् इति पङ्क्तिः तत् अत्र निरूप्यते। तज्जनकेति अपूर्वजनकं यद्विहितनिषिद्धं क्रियादिकं तत्रापि इत्यर्थः। अपूर्वजनके कर्मणि विहितं यत् कर्म वा भवतु निषिद्धं वा कर्म भवतु क्रियादिकं तत्रापि धर्माधर्मशब्दप्रयोगः दृष्टः अस्ति, श्रुतिषु स्मृतिषु च दृष्टः अस्ति। आदिना द्रव्यगुणादीनां ग्रहणम्, अत्र पुनः आदिशब्दः अस्ति क्रियायां विहितनिषिद्धक्रियायाम् अपि इति, तत्र पाठभेदे क्रियादिष्वपि इत्येवं पाठभेदः अस्ति, तत्र आदिशब्दः अस्ति। तत्र आदिशब्देन किं ग्राह्यम् इत्येवं निरूप्यते। द्रव्यगुणादीनां ग्रहणं, द्रव्यस्यापि धर्मत्वम् इष्यते, गुणस्यापि धर्मत्वम् इष्यते। तथा अरुणया पिङ्गाक्ष्या एकहायन्या सोमं क्रीणाति इत्यत्र अरुणशब्दबोध्यस्य आरुण्यरूपगुणस्य धर्मत्वम् इष्यते। द्रव्यस्थलेपि द्रव्यनिरूपणकालेपि तत्र व्रीहिभिर्यजेत इत्यादि द्रव्यादीनामपि धर्मत्वम् इष्यते। वस्तुतः व्रीहिभिर्यजेत इत्यत्र व्रीहित्वजातिरेव तत्र विधीयमाना अस्ति इति कृत्वा सामान्यस्य इदमुदाहरणं भवति। तथापि यत्र कप्रत्ययेन अन्यत्र अन्येन तादृशपदेन यत्र विधानं वर्तते, यथा तेन अक्षमुपाञ्ज्यात् इत्येवं तच्छब्दादिना यत्र विधानमस्ति, तत्र पांस्वादीनां तच्छब्दादीनां बुद्धिस्थविशेषपरामर्शकत्वमिति न्यायेन जातिवाचकत्वमिति निर्बन्धः नास्ति। तादृशस्थले द्रव्यस्य ग्रहणं कर्तुं शक्यते, अतः द्रव्यस्यापि धर्मत्वम् इष्यते। तच्छब्दप्रयोगात् इति मूले अस्ति, तस्य धर्माधर्मशब्दप्रयोगात् इत्यर्थः। नाम क्रियायामपि तच्छब्दप्रयोगः अस्ति इति, धर्माधर्मशब्दप्रयोगः श्रुतिस्मृतिषु दृष्टः। अतः तौ प्राधान्येन इह विचार्येते इत्यस्ति। तौ नाम क्रियाद्रव्यादिरूपधर्माधर्मौ, क्रियात्मकः धर्मः द्रव्यादिरूपधर्मः एव अत्र विशेषतः विचार्यते। इह नाम द्वादशलक्षण्यां प्राधान्येन इति, तत्र प्राधान्येन विचार्येते इति, तेन अपूर्वस्य अभ्युनुज्ञाविधिविषयादीनां च विचारेऽपि न प्रतिज्ञाहानिः। इदानीं सम्प्रत्येव उक्तं चोदना पुनरारम्भः इति सूत्रे अपूर्वस्य साधनं कृतमस्ति, अपूर्वस्य विचारः कृतः अस्ति। केषुचित् अधिकरणेषु अभ्युनुज्ञाविधेः अपि विचारः क्रियते। तर्हि धर्माधर्मयोरेव अत्र विचारः इति उच्यते। तर्हि अपूर्वस्य धर्मत्वं नास्ति भवद्रीत्या क्रियादिधर्मः एव तत्र विशेषतः विचार्यते, अपूर्वरूपधर्मः न। तर्हि अपूर्वस्य यत्र साधनं कृतं विचारश्च कृतः तदधिकरणं शास्त्रे सङ्गतं न स्यात्। यत्र वा अभ्युनुज्ञाविधीनां विषयीकरणं कृतमस्ति, यत्र अभ्युनुज्ञाविधीनां विचारः कृतः अस्ति यस्मिन् अधिकरणे, तत्रापि शास्त्रसङ्गतिर्न स्यात्। किमर्थमिति चेत् अभ्युनुज्ञाविधिविषयीभूतस्य धर्मत्वं न स्वीक्रियते। अतः तत्रापि
विचारविषयत्वं न स्यात् किल, प्रतिज्ञाहानिश्च स्यात् किल, यतोहि धर्मः विचार्यते इत्युक्तम् अग्रे गत्वा अन्यस्यापि विचारः क्रियते इत्येतदर्थमुक्तं प्राधान्येन। धर्माधर्मयोः अत्र प्राधान्येन विचारः क्रियते। तत्सम्बन्धित्वेन तज्जन्य अपूर्वस्य अभ्युनुज्ञाविद्यादीनाञ्च विचारः क्रियते चेदपि प्रतिज्ञाहानिर्नास्ति। अत्र धर्माधर्मौ एव विचार्येते इति नास्ति, धर्माधर्मौ प्राधान्येन विचार्येते, अन्येषामपि अत्र विचारः सह्यते एव इत्यभिप्रायः। विचार्येते इति उक्तञ्च चोदनासूत्रे वार्तिककारैः द्रव्यक्रियागुणादीनां धर्मत्वं स्थापयिष्यते इत्येवं। वार्तिककृतामपि अत्र सम्मतिः प्रदर्श्यते। द्रव्यस्य क्रियायाः गुणस्य च आदिशब्देन जातेः धर्मत्वं स्थापयिष्यते इत्येवम्। एवञ्च द्वादशलक्षण्यां क्रियादिकमेव विचारप्रतिज्ञाविषयः प्राधान्येन अथातो धर्मजिज्ञासा इति प्रतिज्ञायां विचारविषयत्वेन क्रियादिकमेव अत्र ग्राह्यम् इत्येवं। प्राधान्येन तदेव अत्र विवक्षितम्। युक्तञ्च एतत् स्वरूपभेदप्रमाणे च प्रथमाध्यायद्वयेन तृतीयादिभिश्च तत्साधनादीनि निरूप्यन्ते इति सर्वमपि शास्त्रं जिज्ञासापरिकरः एव इति बोध्यम्। इदम् अयं प्राधान्येन क्रियादिकमेव विषयीकृत्य अत्र विचारः प्रस्तूयते इति युक्तं। किमर्थमिति चेत् तत्र प्रथमाध्याये प्रमाणं प्रदर्श्यते, द्वितीयाध्याये स्वरूपतः भेदः प्रदर्श्यते इत्येवमस्ति स्थितिः। अतः एव उक्तं स्वरूपभेदप्रमाणे इत्येवम्। तादृशस्वरूपस्य तादृशक्रियास्वरूपस्य यत् भेदनिरूपणं प्रमाणनिरूपणं वा यद्दृश्यते तदपि इदानीम् उपपद्यते एव। यतोहि क्रियायाः प्रतिज्ञाविषयत्वे क्रियायाः भेदः यः निरूप्यमाणः तादृशक्रियां प्रति प्रमाणस्य निरूप्यमाणत्वम् इदं सर्वं युज्यते। तृतीयादिभिश्च अध्यायैः तृतीयाध्यायादिषु तत्र क्रियायाः एव विशेषतः अङ्गाङ्गीभावादिकं चिन्त्यते, तत् साधनादीनि निरूप्यन्ते। इत्येवं सर्वमपि शास्त्रं जिज्ञासापरिकरः इति वक्तुं शक्यते। कदा क्रियात्मकधर्मग्रहणम् इति कृतं चेत् विचारविषयत्वेन प्राधान्येन विचारविषयत्वेन प्रतिज्ञासूत्रे तद् विवक्षितं चेत् अग्रे यद्यन्निरूपणमस्ति, प्रथमाध्याये क्रियायाः प्रमाणनिरूपणं, द्वितीयाध्याये तस्य क्रियायाः स्वरूपतः भेदनिरूपणं, तृतीयादिभिः अध्यायैः तत्र क्रियासम्बन्धित्वेन यद्यन्निरूपणमस्ति तत्सर्वं जिज्ञासापरिकरत्वेन स्वीकर्तुं शक्यते। अतः क्रियादिरूपस्य धर्मस्य अत्र विचारविषयत्वं प्राधान्येन कृतमस्ति इति वक्तुं शक्यते। इत्येवं भागः समाप्तः। अग्रे धर्माधर्मयोः किं लक्षणं भवितुमर्हति इत्येवं लक्षणस्य आक्षेपः तन्मुखेन लक्षणं परिष्क्रियते। अथ किन्नाम धर्मत्वम् अधर्मत्वं वा, न तावद्विहितक्रियात्वं निषिद्धक्रियात्वं वा तत्। विहितक्रियात्वं धर्मत्वं, निषिद्धक्रियात्वम् अधर्मत्वमिति भवतु इति चेत् तन्न। विहितनिषिद्धद्रव्यादौ तदनापत्तेः सम्प्रत्येवोक्तं द्रव्यस्यापि धर्मत्वमिष्यते इति। अतः विहितं निषिद्धं वा यद्द्रव्यं तस्य धर्मत्वं न स्यात्, यतोहि क्रियात्वघटितलक्षणमुक्तं, क्रियात्वं द्रव्येषु नास्ति इत्येवम्। तदेव उपपाद्यते। न हि फलार्थगुणानुष्ठातॄणां यज्ञे रजताद्यनुष्ठातॄणाञ्च धार्मिकः अधार्मिकः इति व्यवहाराभावः। फलार्थं गुणः दध्नेन्द्रियकामस्य जुहुयादित्यस्मिन् स्थले वर्तते। तत्र फलाय गुणः विधीयते, दधिरूपगुणः इन्द्रियरूपफलोद्देशेन विधीयते। अतः फलार्थगुणानुष्ठाता कश्चित् पुरुषः, नाम इन्द्रियं मम भवतु इति विचिन्त्य अग्निहोत्रहोमे दध्नः उपादानं यः करोति सः, तस्य यज्ञे रजताद्यनुष्ठातॄणाञ्च। इदानीं बर्हिषि रजतं न देयम् इत्यस्ति, बर्हिषि इत्यनेन यज्ञे इत्येवम् अर्थः स्वीक्रियते। अतः यज्ञादौ रजतदानं निषिद्धमस्ति। अतः रजताद्यनुष्ठातॄणां देयत्वेन रजतं येन स्वीकृतमस्ति निषिद्धाचरणं क्रियमाणमस्ति, निषिद्धं द्रव्यं येन स्वीकृतमस्ति
तत्र धार्मिकः अधार्मिकः इति व्यवहारः अस्ति यथा क्रममन्वयः। फलार्थगुणानुष्ठातॄणां धार्मिकः इति व्यवहारः अस्ति। यज्ञे रजताद्यनुष्ठातॄणाम् अधार्मिकः इति व्यवहारः अस्ति। अयं व्यवहारः न स्यात्। यदि द्रव्यस्य धर्मत्वं नेष्यते अयं व्यवहारो न स्यात्। न हि व्यवहाराभावः ग्रन्थः कथमस्ति इति चेत् तेषु तथा व्यवहाराभावो नास्तीति न, व्यवहारः अस्त्येव। व्यवहाराभावः न हि, नाम व्यवहारः अस्त्येव। तद्भवता उपपादितं न स्यात्। तथात्वे इन्द्रियकामाद्यधिकरणादौ शास्त्रसङ्गत्यनापत्तेश्च। तथात्वे अस्तु तत्र व्यवहारो नास्ति इत्येवं तेषां धर्मत्वं नेष्यते एव इत्येवं किञ्चित् परिहारः उच्यते। तत्र नियमेन धार्मिकः इति कथम् उपपादयितुं शक्यते चेत् तेन अग्निहोत्रहोमः क्रियते एव। अग्निहोत्रहोममनादाय दध्ना फलोत्पत्तिः इति वक्तुं न शक्यते। अतः अग्निहोत्रहोमस्य अनुष्ठानं कर्तव्यमेव। तादृश अग्निहोत्रहोमानुष्ठानं कृतमस्ति इति कृत्वा धार्मिकः इति वक्तुं शक्यते। एवञ्च तत्र रजतदानं तेन कृतं। रजतं निषिद्धं सत्यं, तत्सम्बन्धि रजतदानमपि निषेधविषयः इति वक्तुं शक्यते। अतः तादृश निषिद्धद्रव्यसम्बन्धिक्रियायाः अनुष्ठानं कृतमस्ति इति कृत्वा अधार्मिकः इति उपपादयितुं शक्यते किल इति यदि उच्यते। तथात्वे इदमन्यथापि उपपादयितुं शक्यते किल इति यदि उच्यते, तर्हि इन्द्रियकामाद्यधिकरणादौ शास्त्रसङ्गत्तनापत्तेश्च। इन्द्रियकामाद्यधिकरणादौ, अधिकरणं नाम दध्रेन्द्रियकामस्य जुहुजादित्यधिकरणं। तत्र फलार्थगुण स्य निरूपणं कृतमस्ति। तर्हि तस्य धर्मत्वमेव नास्ति चेत्, तस्य द्रव्यस्य धर्मत्वमेव नास्ति चेत्, तर्हि इदम् अधिकरणं किमर्थं शास्त्रे आगतं? शास्त्रे इदम् अधिकरणं सङ्गतं न स्यात्, शास्त्रेण सङ्गतिर्न स्यात् इत्येवम् आपत्तिः। तस्य धर्मत्वाभावे तज्जन्य अदृष्टस्य धर्मत्वाभावेन कीर्तननाश्यत्व अनापत्तेश्च शास्त्रसङ्गतिः अन्यथाप्युपादयितुं शक्यते। कथमिति चेत् इदानीं सम्प्रत्येव उक्तं प्राधान्येन विचार्येते इत्येवम्। अतः अन्यस्मिन् अभ्युनज्ञाविधीनामपि अधिकरणेषु चिन्तनं युज्यते इति पूर्वं व्यवस्थापितं। प्राधान्येन धर्मस्य विचारः क्रियते। द्रव्यादीनामपि विचारः क्रियते चेत् दोषो नास्ति, अतः शास्त्रसङ्गतिर्वक्तुं शक्यते इति यदि उच्यते, अन्यद्दोषं तस्य धर्मत्वाभावे तज्जन्य अदृष्टस्य धर्मत्वाभावेन। यदि द्रव्यं धर्मः न स्यात् तर्हि द्रव्यजन्यं यददृष्टं तस्यापि धर्मत्वमिति न स्यात्। तर्हि कीर्तननाशत्व अनापत्तेश्च। तर्हि कीर्तनेन कस्य नाशो भविष्यति? एवं यतोहि यागेन इन्द्रियार्थमपूर्वं नोत्पद्यते, यतोहि दध्नः एव करणत्वमस्ति। तर्हि दध्ना अपूर्वं जायते इति वक्तव्यम्। तस्य अपूर्वस्य धर्मत्वमिति व्यवहारः न स्यात्। जनकस्य धर्मत्वमिति यदि व्यवहारः अस्ति, तज्जन्य अपूर्वस्यापि धर्मत्वमिति वक्तुं शक्यते। प्रकृते इदानीं जनकस्य द्रव्यस्य धर्मत्वं नास्ति चेत् तज्जन्यापूर्वस्य धर्मत्वमिति वक्तुं न शक्यते इति कृत्वा मया तत्र अग्निहोत्रे कर्मणि इन्द्रिय लाभार्थं दधि स्वीकृतम् इति स्वस्य यदि सङ्कीर्तनं करोति, तर्हि तस्य अपूर्वस्य नाशः न स्यात्, यतोहि तस्य धर्मत्वमेव भवता नाङ्गीक्रियते इति कृत्वा। अतः विहितक्रियात्वं धर्मत्वं, निषिद्धक्रियात्वम् अधर्मत्वम् इति लक्षणं नेष्यते। अस्तु, क्रियात्वम् अस्तीति कृत्वा द्रव्ये अव्याप्तं लक्षणम् अस्ति, क्रियात्वं निष्कासयामः इति शङ्का। नापि क्रियात्वरहितं तत् विवाहार्थ अनृतवदनादौ अभ्युनज्ञाविधिविषये धर्मत्वापत्तेः। क्रियात्वरहितं धर्मत्वं भवतु इत्यस्य कः अर्थः? विहितत्वं धर्मत्वं, निषिद्धत्वम् अधर्मत्वम् इत्येव भवतु। क्रियात्वं निष्कासयामः। विहितत्वं दधिरूपद्रव्यस्याप्यस्ति, यागरूपक्रियायाः अपि वर्तते। निषिद्धत्वं रजतरूपद्रव्यस्याप्यस्ति इत्येवं रूपेण अत्र द्रव्यादिष्वपि धर्मत्वम् अधर्मत्वं वक्तुं शक्यते किल इति जिज्ञासायां द्वितीयं लक्षणमुक्तं। क्रियात्वरहितं विहितत्वं निषिद्धत्वमेव धर्मत्व अधर्मत्वयोः स्वरूपं भवतु इति तदपि न। विवाहार्थ अनृतवदनादौ अभ्युनज्ञाविधिविषये धर्मत्वापत्तेः।
विवाहार्थ अनृतवदनं तत्र स्मृतिषु पुराणादिषु च श्रूयते। तादृश अनृतवदनस्य अभ्युनज्ञाविधिविषयीभूतस्य धर्मत्वमापद्येत यतो हि विहितत्वमस्ति। विहितत्वं च विधिविषयीभूतत्वमस्तीति कृत्वा तस्यापि धर्मत्वं स्यात्। किञ्च निषिद्धत्वम् अधर्मत्वम् इत्येवं यदि उच्यते तर्हि षोडशिग्रहणे अधर्मत्वापत्तेश्च। नातिरात्रे षोडशिनं गृह्णाति इति निषेधः अस्ति। तादृशनिषेधविषयीभूतं यत् षोडशिग्रहणं तन्निषिद्धं जातम् इति कृत्वा निषिद्धत्वमस्ति इति कृत्वा तत्र षोडशिग्रहणस्य अधर्मत्वम् आपद्येते इति अतिव्याप्तिः प्रदर्शिता। पूर्वं विहितक्रियात्वं धर्मत्वम् इत्युच्यते चेत् अव्याप्तिरुक्ता द्रव्यादौ। क्रियात्वं निष्कास्य केवलं विहितत्वं धर्मत्वम् इति यदि उच्यते तर्हि तत्र अतिव्याप्तिः उभयत्रापि प्रदर्शिता इत्येवम् अत्र धर्माधर्मयोः लक्षणं निर्वक्तुं न शक्यते इत्येवं शङ्का। इति चेत् पर्यन्तं शङ्का तस्य व्याख्यानम् उच्यते। धर्माधर्मौ लक्षयितुं पृच्छति अथेति इत्येवम्। इतः प्रभृति व्याख्यानं प्रभृति अग्रिमकक्षायां पश्यामः। नमस्कारः।